నేను தலையை லேசா அந்த இது பாத்துங்க
या आयुषा या इन्द्रं गच्छतु ते मदया वायो मारो अथो मानो अजीजानक दीवश्चित्रां कथन्यतो ज्योतिर्वैश्वाः नाराहुः प्रेहात् पवमानः अजायिजानात् दीवश्चित्रां कन्यादो ज्योतिः वाश्वरो वा प्रेहो हरि स्वारासैन्दवो मदायव अनागिराः माधो हर्षाः विहो वा रायो हरि वारि स्वारासैन्दवो वा
Muvosunaha Karshunvaji Niyakramanik Auhova Hojita Bhavo Gavona Purnaya Kresha Ayaso Nantakarsha Apatvachan Vaishakya so akramo Nanto Hali Krishna Abadvacha Abadnau Koikama Salima Artha Rado Vitsa Amansara Udaha Sada Uhoba Vindana Yeraya Swata Raya Ahuva Uhoba Yaso Yamaro Shaya Ahuva Uhoba Hinmano Mantra Ayurhodi Ahuva Uhoba Savori Pamasva Yavita Indram Mitra Yandave Oba Oba Bhamdihang Sam Mahiraka Oba Odita Yavihi Paisrava Yasta Indau Madayishva Avahana Vadoha Naho Ali Ayavika Auhava Auhohi Auhoha Auhova Parisrava Yastayinda Auhova Auhohi Auhova Auhova Madeshuva Avahana Auhova Auhohi Auhova Auhova Madirnava Ayavi Kaisrava Yasta Indo Adayishova Avahana Vairnava Auhova Ojita Haridiksha Koi Saradrayi Koi Haradvaja Koi Rohandhasa Swano Arjaha Pavova Grahayo Hayi Chitradahat Achitradahat Achitradahat Shaharahi Varshaharahi Shaharahi Mahanmitraha Mahanmitraha Mahanmitrahi Nadarshataha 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 Samsoryahi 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 Naridyutahi Naridyutahi Naridyutavoma Ade Daksham Mayokovam Prathimakya Preni Mahi Pandamaha Jiya Guru Sreha Uhoha Uhoha
वेदाक्षं वायोभूवा वह्निमद्या प्रेणी महोहायि पान्तामाः ईयाः ओरोहा स्वेहाम् आदेरसंमयः ओहायि वह्निमद्या प्रेणी महोहायि पान्तामाः ऊर्स्वहम् इडाभाः ओ ये अध्वर्यो निभायस्वोताः सोमां पावित्राणायाः पुनाः इन्द्राः यापातवे ओ अद्रि सुतम् ओ माः सोमां पावि ओत्राणायाः पुनाः आय्याः यापातवे समाधियावाताहि धाराः सुता स्याः धासाः उरोगा तत्सबन्धीधावती आगस्वा सहस्रिणा उवाहि उवाहो ह्रीं सोमा सुवीर्याम् तुवाहि तुवाहोहि अस्मे श्रवा सिद्धारया तुवाहि तुवाहो उहोपा अनुप्रज्ञासहायाः वादन्नवीयोक्रमोः वृषायि जानाः दासु हिमाये ह्रीया हरिणा इहा सोमकिमा तामा इहा आभारि इहा द्रोणानिरो रुवा इहा सीरा इहा योनो मनायेसुवा इहा हरिषा सोमन्तिमन्तमो चित्रोणा नीराओ रोवात सीरावा योनो वाहने इम्माये शोभा हरिषा सोमन्तिम कामाः हरिषा सोम योमत्तमः अभिद्रोणाः नीरोरूपते सायिगन्यो नाः गुहायि वानायिषु वाः ओ येका विषासोमा योमान् आसारि विषादेवाहि वार्षौराताः विषाधर्माः ईया नायिगद्धिषे इडाभाः ओ येका दिशे पवा स्वधायो वाः सुभोवा विद्यमानो मनीषिः इन्दोरुचा अभिगो वाः औरोवा उपेयिः मन्द्रयासो माधारया वृषावान् स्वादायिवायुः अव्याः वाराहुः गिरस्मयोः आयासो मसुकृत्यया महान् सन्नाः ध्यावार्थाः मान्दानाये प्रेषायासाहि औ
ये अयं दिशा शानाय हायिका ॐ हरि माना साचायिका ॐ हरि निम्बाना पियो हवा ब्रेहो हरि प्राणाइनो या माहे माही या वो मिन्न बिखरसाई या अपाये दाईवा उवा आयासिया प्राणाइंदो या हरिया माहे तुया और मिन्न बिखरसाया अभाये दाईवा उवा ये आयासिया या हरि आपद्घ्नान्ता या हरि पतानि माहा ओहोवा अपसो आरावणा या हरि दक्षिणा इंद्रा या हरि स्यानायि ता ओहोवा ये पुनर्सो माथा ओहोवा राया आपो वसानो ऋषि आराधना यो नायि माता स्यासा उहोवा दासी उत्सदेवो आयिरा उहोवा या पुराणसो माधाराय आपोमसानो हर्षासि भारतन्थायो निवृतस्यासि दासि स्वरेवो आयिरा उहोवा या प्राणसो माधाराय आपो वसनो ऋषस्योहा ओहा आरत्रथायो निवेदस्येद स्योहा ओहा उत्सदाहिवा ओहा हिरण्याया आपो वासा नो हर्षसि आराधनाथा योनिमाता स्यासीदसि उत्सदायिवा हिरण्याया ओ ये आयि पुनः नासो माधारया आपो वसा नो ऋषसि आरत्नथा योनिवृता स्यासीदसि उत्सो
वसानाहो शासी आरत्नतायो निवृतस्यासाहो दासी उत्साहो दायिवो हिरो वा न्यायो हरि प्राणसोमथा राया आहो वसाह शासी आराह औवा तथायो निराह स्यासाह दासी उत्साह औवा दायिवो विराह पुराणस्व मधारयाम अपोवसाः नो आर्षासि आरत्नतायो निवृतस्य सीदसाहि उत्सोदायिवः हिराः आहुवाः ये न्यायः मानसो मधारयाः ये आपो वसाः नाः शासी आरत्नताः योनिमृताः स्यासाः औः दासी उत्साहोः दायिवोः गिराः सोमधारयावो आवो हाये आपो वसनो स्योहा ओ हाये आरत्नतायो निवृतसिद्ध स्योहा ओ हाये उत्सोदायिवाः ओहा ओहाये ओहोयि ओहोवा हिरण्याया ओहोवा सदोभिषाः ओहोवा वावोवा आरत्नतायो निवृतसिद्ध उत्सारेराः वो भावो वा वो भावो वा वो भावो वा वो ये हिरण्यया आरत्नतायो निवृतसिद्ध स्योः भावो वा वो उत्सदेवो हिरण्यः हिराभाः वो ये वो
विश्वादितुविता करेमा पुराणस्व महाधाराय आपोमसारो हरिषस्यार्धायो निवृतस्य सायिदासायि वो हाहुवा उत्सो देवो हिराय वो हाहुवा न्याया ओहोवा ओहिता पुनाः नाहसो आराय आपोह वसानाः शासि आराधनाः यो निवृताः स्यासाः दासि उत्साह दायिवो गिराः न्यायः परितोषि शताहुवाः सोता सोमो युक्तमन्हवीः सोमो यो तवाहुवाः हाविः धन्वायोडर्यो सुवन्ताराः धन्वायः नर्यो सुवाहुवाः नारा सुषावसो मन्दिभिः सुषावसो महाहुवाः रायिभिः परितोषि चाकासोता औवा ईया आहुवा सोमो युक्तमन्हवीः सोमो यो अमन्हवीः औवा ईया आहुवा धन्वायोडर्यो सुवन्ताराः धन्वायः नर्यो आसुः आन्तारा औवा ईया आहुवा सुषावसो मन्त्रिभिः सुषावसो मामाद्रिभाय औवा ईया आहुवा औहरि परितोषि शतासुतम् औहरि औवा सोमो युक्तमन्हवीः औहरि औवा धन्वायोडर्यो सुवन्ताराः औहरि औवा सुषावसो मन्त्रिभिः औहरि ये पारि तोञ्जनाः सुतम् आहुवा सोमो युक्तमन्हवीः आहुवा धन्वायोडर्यो सुवन्ताराः सुषावासो मम द्रायि भायि परितोषिञ्चकासुतं ये सोमो तावन्हारि दाथा हाय वायोडर्यो सोऽन्तारा सोषा हाय वासो मम
โสมาโมมาตราหิโกหะหิปะริโตชุนกาสุตัมอิหาโสยุตตังหาริอิหาเห็นไหมโยนริโยอัปสุวันตาราอิหาสุชาวาโสอิหาอามาหัตราอิหาอุโหบาอิหาปาริโตชะตาสุขังอิหาโสยุตตามังหาริอิหาวาโอบาทันวายโยนริโยอัปสุวันตาราอิหาวาโอปาสุชาวาโสอิหาวาโอปาวามัตรายิหิอิหาวาโอปาวานิโตชุจตาสุตามโสโมยาบุรามันหาปายิหิดาธาโอปาวายโยนริโยอัปสุวันตาราสุชาวาโสมามัจจิยาภาโออิตาปาริโตชะตาสุขังโอปาโสโมยุตตามังหาวิหิทานวายโยทายริโยสุวันตาราสุชาวาโสภาวามัจจิยาภาโออิตาปาริโตชะตาสุขังโสยุตตาอาริทันมายโยนริโยอัปสุวาตาราสุชาวาโสภาโมบาตราหิโมหะหิปริโตชาหิสตาสรามไอหิไอหิไอหาหิวาอิยาโสโมโยอมันคลีไอหิไอหิไอหาหิวาอิยาสัมมาโยกันโยสุวันตราไอหิไอหิไอหาหิวาอิยาสาโสมัตติภาไอหิไอหิไอหาหิวาอิยาโอนิตาอุปาอุปะอุปาอุปาอุปะริโตชิจตาสุตังอุปาอุปะอุปาอุปาอุปะโสโมยุตตังหามิหิอุปาอุปะอุปาอุปาอุปะทันวายโยนริโยสุวันตาราอุปาอุปะอุปาอุปาอุปะสุชาวโสมามัจจิหิอุปาอุปะอุปาอุปาอุปาอุปาหารุหารุหารุวาปริโตชินจตาสุตังอุปาหารุหารุหารุวาปริโตชินจตาสุตังอิหาอุปาหารุหารุหารุวาปริโตชินจตาสุตังชรโมเบรหะอุปาหารุหารุหารุวาปริโตชินจตาสุตังโสยุตตามันหาวิหิทันวายโยนริโยสุวันตาราสุชาวาโสหาวุหาวุหาวุวาเย
मत्रिभिः आवो वा आवो वा आवो वा आवो वा तरितोषिञ्चता सुतं सोमो युक्तामन्हाभिः तन्वायोडर्यो सुमन्तारा सुषामसोममा आवो वा आवो वा आवो वा आवो वा रायिभिः आसो स्वानो आद्रायि भावो वा हिरोहाराण्यव्ययाः जानावो वा नापावो वा विषमोर्विषद्धैः सादावो वा वानावो वा सुरार्षायि आमसो स्वा नो अद्रायिभिः तिरोवारा याहुवाः याया जनो नाभो रायि चामोः दिशाहुवाः हारिः सदोवाणे सुराहुवाः धीशे आसो स्वानो अद्रिभायिः हिरोहाराणि आव्यायाः जनोर्विजामोः विषाद्धारीः सदोवानाहि क्षोदधिषो येना आसो स्वानो अद्रिभिः हिरोहाराणि अव्यया जनोर्विषमोर्विषद्धैः औवाहि ओवा सदोमने शोदौ वाहि ओवा त्रिषा औवा ओयिता रसोमदा वावीतायै सिन्धोर्नापायित्याहुवाः नासा अंशोपाय सामदायिरो नजाहुवाः ग्रेभिः आच्छाघोषां मधाहुवाः श्रोतां रासोदेवीः तयो हि सिन्धुर्नभिज्ञेह रसो हि आंशावो वा पायावो वा सामिरो न जः ग्रेभिर्हयि आच्छावो वा कोशावो वा मधुस्रा ओजिता रासो देववीतयाहि साइन्धुर्नविद्ये अर्णसां श्रोपयसामजिरो न जोः हिम्माः देवीः अच्छा कोशां मधौ हिम्माः श्रुतां औगीता रासोदेवावीतये सिन्धो नापाः औवा ये अर्णसाः आहुवाः अंशोपया औवाहि सामदिरो जाग्रेभिः आहुवाः अच्छा कोशम् औवाहि माधोश्चोदाः सोमरायिवावीतयाहि सिन्धोर्नपाहि ये अर्णसाः इहाः आंशोस्पाय आरोह सामदिरो जाग्रेभिः इह
आदिधाः आच्छाः कोशाम् आहोः मधुश्चोदाः औसोमः पुष्पाणाः सोत्रेभिः आविष्णुभिरवीणाः आश्वो ये हरिताय कालिधाराय मन्द्राय धारया सोमगोष्वान् सोकृभायिः आविष्णुभिरवीणाम् आश्वायेव हरितायातिधाराय मन्द्राय राया ये अधीष्णोभिरावुवाः वीरिणा आश्वा एव हरितायातिधावुवाः राय मान्द्रा यायातिधावुवाः राय सोमुष्टानसोकृति ये अधीष्णुभिरवीः ताम् आश्रयेव हरितायाः तायिधारया मान्त्रयायौवातीहा राया औहोवा सोपुष्पाणसोत्रे भाये अहिष्णुभिरवीः ताम् अहिष्णुभिरवीः ताम् अश्वयेव हरितायातायिधा रयावुवाः आन्द्रा यायातीथा राया औहोवा ओयित्रा सोष्वाणसोत्रिधि औहोवि विष्णुभिरवीणाम् आश्वरेव हरिताया विधारायौ वावो वा मन्द्रयायातीथा हिं हिं रायो हरि तमांसो वारारण सख्यैन्दो दिवायि दिवायि दिवे पुरोणिमप्रोचरन्तिमाः मामा अवहरिधि कृष्णाः इहारि आहरि आह औहोवा भूहोवा तवा आहंसो मरण सख्यायिन्दो दिवाओः दायिवे पूर्वयोभ्रोणचन्ति महावा पारवतोः धायिङ्ग्रवीतो वा आहिहो हरि हंसो महारारा साख्यायिन्दो विवेदायिवे पूर्वयोभ्रोणि चरन्ति माम् आवाहयि पारिथायिङ्ग्रा इतो वा आयिहो हयि तमहंसो मरो होरणाः साख्यायिन्दो दिवायि दिवे पूरो नायिवाः प्रोनिचराः पारी भैङ्ग्राः हिताः तमहंसो मरण सख्यायिन्दो दिवे दिवायि सख्यैन्दो दिवे दायिवे पूर्वणिमप्रोणिचरन्ति मामा
इहाहि ओ ये विद्यमानः स्वस्त्याः सामुद्रैव चमिन्वसामैरायिम्पैषा गम्बहुलां पूरोस्तेहा पवमानाओ धियो वा शासो हरि विद्यमानः स्वस्ताय चामीन्वासाय रायाय ईशा गम्बहुलं सूरोस्पृहाः पवाः मानाहो धियार्षसि विद्यमानः सुहस्तियाः सामोद्रैव शनिवसानैरायिम्पैषा गम्बहुलं पुरो श्रां पावमानः शासि प्रत्याये मानस्वस्त्याओ समुद्रे वाचमिन्वसाओ रायिम्पिषङ्गं बहुलं पुरस्पृहाओ पावमानाः धियो वा शासो हरि विद्यमानः स्वस्त्यो वाहि समुद्रायिवा चामीन्वासि रायायिम्पीषा गम्बहुलं पूरोस्पृहां पावमानाः धियो वा शासो हरि विद्यमानः स्वस्त्याः समुद्रायिवा समायिवासि रायिम्पिषङ्गं बहुलं पुरस्पृहाओ पावमानाः धियो वा शासो हरि विद्यमानः स्वस्त्याः समुद्रे वा चामिन्वसि रायिम्पीषाः गम्बहुलं पुरस्पृहं पवमानाः धियर्षासामि विद्यमानः सुभाः स्त्याः समोः देवाः चामिन्वसानि रयायिम्भोरि ईशाः गम्बहुलां पूरस्पृहां पवाहो मानाहो धीर्षसाः वाजिजिवाहं आहाय सोमासायावाहाय वन्दे मदीयां मादाहं आहाय समुद्रस्याधिविष्टपे मानायिषायिनाः आहाय वत्सरासो मादाच्युताः आहाय ओ यिता आहि सोमा सावुवाः यावः पावतरिमा यावुवाः मादा समुद्रस्या हिविष्टामे मनावुवाये क्षीणः वात्सारासः मदावुवाः च्योतः अभिसोमसहायवः भवन्ते मदीयं समुद्रस्याधिविष्टपे मनीषि अप्सरासो मदच्यो
मध्यं पदं भवन्ते मदीयां होयि मादां समुद्रस्याभिविष्टमेवीनाः मानाहोयि शायिनाः मत्सरा सोमदच्युताः मादाहोयि स्योताः अभायि सोमाः औहो सहायवाः पवान्ते माः औहो यमदां समोदस्याः औहो दिविकवायि ओये महानाः औहो शीनाः ओपा अक्षरासो मादा च्योतः अभिसो मसायः औहो अमाः प्रेमावो यमदं समो ग्रस्यावो दृष्टवे मणिराः औहि मत्साः रासावो मदस्योगाः विसोवासायाः पवाः देवावो यमदं समो ग्रस्यावो कृष्णवे मणिनाः मत्साः रासावो मदस्योगाः अभिसोमसहायाः भवन्तायिमा दीयां मादां समुद्रस्याभिविष्टपाणि मानाय शायिनः मात्सरासो मादाः स्योताः प्राणसो माजा पारिप्रियाः त्वं विप्रो भवं गायिराः कामाः माध्वायज्ञाः वायिमाः पुरोवा शानः इन्द्राय वादायि मादाः सोमो मृत्पदायि सूताः स आश्रधारः अतिहव्यमाहारशातिः कामायि मार्जाः दिहायाः ओहो विदिता इन्द्राय पार्वते मदाः सोमो मारुः देहो हि सूताः सहस्रधारः अतिहव्यमाः शातावो अमीहो हि मार्जाः हि आयाः जिता इन्द्रायाः पावकायि मदः सोमो मृत्वतायि सूताः सहस्रधारः अतिहव्यमाः क्षाति कामाहो वाहै मार्जाः यावः पादस्वाचसाः अभिविश्वा दिवारियाः मंसाः मोरा द्रप्रसमेनि धर्मन् गायिवाये ध्यासो मत्सराः आत्मानां शिक्षतभावानि प्रामतिधारया मृत्वन्तो मत्सरा इन्द्रियाः आयाः आहायिथा अभाये प्रायाः
मृषा ओय प्रतु इहा लवा परितो सन्निषेदा ओय प्रभि इहा पुना नो अभिवाज वर्षा ओ अश्वम् इहा नत्वा वाजिनं रचेतः ओ अच्छ इहा बर्हायिः राशनाधायिः नाहयानुगाहायि क्रतु ये प्रतु द्रवा द्रवा परिगोः सन्निषीदा नृभिः ये नृभिः पुनः अभिवाज मृषा अश्वम् ये अश्वा नत्वा वाजिनं रचेतः अच्छ ये अक्षा बर्हायिः रशनाभिः आये याहुवा तायि प्रतुद्रा वाकरिकोशं निषेदा सायिदा ओहोय पुनानोऽभिवा जामाहर्षा आहर्षा ओहोय अश्वन्नत्वा वाजिनं वा छायान्ताः यान्ता ओहोय अच्छा बर्हायिः रशनाभिः आये याहुवा तायि आवोहा प्रातुद्रवा परिगोः सन्निषेदा रथायः पुनानो अभिवाज मृषा अश्वन्नत्वा वाजिनं वर्जयन्तः आवोहा अच्छा बर्हायिः राशनाधायिः दायान्तायि प्रातो द्रवादिकोशां निषेदा रथायः पुनानो अभिवाज मृषा अश्वन्नत्वा वाजिनं वा जायान्ताः अच्छा बर्हायिः राशनाधायिः नायान्तायि प्राकार्याः कुशनेवाः ध्रुवाणाः देवो देवाः नान्यरिमाः विवाति मयूराकाः शुचिबन्धो भावाकाः पदावाराः ओ धियाहि धीराः भान् प्रकार्याः कुशलेवाः ध्रुवाणाः देवो देवाः नान्यरिमाः विवाति मयूराकाः शुचिबन्धो भावाकाः पदावाराः ओ धियाः धीरे भान् प्रकार्यकुशलेव ब्रोवाणो देवः देवानान्यरिमा देवाति माहि प्रदशुचिबन्धुः पावाकः पादा पराहोभ्येरिराः हाउवाः हान् उपराकाव्याः कुशलेव ब्रुवाणः देवो देवाः नाञ्जनी मा विभक्ति आयुर्गदाः शुचिताः भुक्मवाकाः हाउवाः भुवे आदावराः अधिकाः
तिस्रो वाचाः ईरय विप्रवन्निः ओया ओरै तिस्रो वाचाः ईरय विप्रवन्निः आ ओया ओरै तिस्रो वाचाः ईरय विप्रवन्निः ओया इहोया ओरै तिस्रो वाचाः ईरय विप्रवन्निः ओया इहोया ओरै तिस्रो वाचाः ईरय विप्रवन्निः इहोया इहोया बाहोरिह तिस्रो वाचाः ईरय विप्रवन्निः इहोवा इहोवा तिस्रो वाचाः ईरय विप्रवन्निः इहोवा तिस्रो वाचाः ईरय विप्रवन्निः तिस्रो वाचाः ईरय विप्रवन्निः तिस्रो वाचाः ईरय विप्रवन्निः तस्य धारै ब्रह्म नो मनीषा होय गावो युक्तानि भोपतिं पृच्छमानः इह होय सोमयन्तानि मातयः अस्याः प्रेषाः हेमनाः पूयमानः भूराय अस्याः प्रेषाः हेमनाः पूयमानः हाय भुवाय देवाः देवालयैभिः समकृतरसा होय सुताः ममालित्रां परिदेविरेभान् गीताः वसाद्माः पशुन्ति होता पशुद्माः तीः होताः अस्य प्रेषाः हेमनाः पूयमानः देवो देवाणैः समकृतरसां सुतः पवाणैत्रां परिदेविरेभान् पशो सोमं भवते जनिता मातायिनाः जनिता दिवो जनिता प्रेक्षायुर्याः जनिता मे जनितासु श्रियास्या जनितेन्द्रास्या जनितो दावायस्नो सोमं भवते जनिता ये माता चरिता दिवो जनिता प्रसव्याः जनायिता चरिता सो प्रियास्याः चरितेन्द्रस्य जनितो प्रविष्णो
जनीतामदीना जनितादाय ओह जनिता पृथिव्याः जनिताग्नायैः जानिकाः सूर्यस्य जनत होय जनत होय जनत होय जनात जनितेन्द्रास्या जनितो आवायिष्ठो जनत्थाव जनदाव जनत होय जनते होय सोमस्तवा रे जनितामदीना जनितादाय ओ जनिता पृथिव्याः जनिताग्नायैः जानिताः सूर्यस्य जनदाव जनते होय जनितेन्द्रास्या जनितो तावायिष्णो ओहाहि या ओहाये आभित्रिपा आमृषम्बयोधा अंगोषिणाम् आवाव शन्तवाणी वानावसा नो वरोणो न सिंहो ओहायै ओहा या ओहाये वीरप्रदाः गायते रियाणाहि होय अक्रान् समुद्रप्रसमेविध मान् होय जनिं राजावस्य गो पाः होय वृषा पवित्रे अधिसारो अन्यायि हो बृहत्सोमो आग्ने सानो अग्रातो ओवाः ये सारो अग्रीखाणि क्रान्ति हरिरासिध्यमानाः सायिरान् वानाः जलधरे पुराणाः रेभिः याताः ऋते निर्निजान्ताः आतः मादीः नयिताः स्वाधा उहोवा तानि कृन्याः होय हरिरासित्य मानः होय सीदन्मनस्य जठरे पुराणाः होय पृथिव्यः कृते निर्निजान्ताः होय अतो नायं जानेताः स्वाधा उहोवा येषः स्याताः इन्द्रासो वृषाये कृष्णाः पारिवारित्रेक्षाः सहसाये श्रादाः सतता भूरिदाः शश्वच्छश्वाये कामाः वैरावाचिये याः स्थात् आवो हयि इहाः आवस्वसो मावधो मान्त्रेतावा अपोवसाः नोमधि स्वानो ययि आवद्रोणा लीघ्रवन्दिरोः आवो हयि इहाः मादित्तमो वत्सरः
सोमसोऽस्मि कण्ठे गौर्याः या इन्द्रेण जयावतीर्ष्णामयन्ति शोभाथामस्येरणस्वराज्यम् इत्थाय सोपायन्नादो ब्रह्माकारवर्धनम् पवित्रमध्यन्नोदसाये चित्या विश्वासाये वर्चन्नस्वराज्यम् इन्द्रोपदाय वावे देशवसे दत्तहार्गीः कामिन्मानत्सायेषु विवर्धे हे सवादेषु प्रणोदिशते इन्द्रदुभ्यमिदत्रिवोणुक्तम् वज्रिन् वीर्यम् यद्धत्यम् मायिनम् वेगन्तावत्यम् मायावादीर्जन्मणस्वराज्यम् प्रेत्यदेविष्णुधीनाथे वज्रोणियंसते इन्द्रागन्धम् येषामोहनो वृत्रज्ञया आभोर्जन्मणस्वराज्यम् यादुदीरता आदियोधिष्ठरे दीयावेशम् चंद्रमा स्वाहा नमो हिरण्यने वनद्विन्दन्ति विद्युतो विद्यन्ते अस्य रोदसी प्रतिप्रियतामप्रासंक्षणं वासुवाहनम् स्तोमेधिर्भूषादिप्रादेवाद्भीमश्लोकम् धीमहि वन्दे वादनम्